जोटसेमावर्धन्तु वाङ्गिरः द्युम्नैर्वाजेभिरागतम् वाजश्च मे प्रसवश्च मे प्रियतिश्च मे प्रसिद्धिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे शुभश्च मे प्राणश्च मे पानश्च मे व्यानश्च मे सुश्च मे चित्तञ्च मे आधीतञ्च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रञ्च मे दक्षश्च मे बलञ्च मे ओजश्च मे सहश्च मे आजुश्च मे जरा च मे आत्मा च मे तनूश्च मे शर्म च मे वर्म च मे अङ्गानि च मे स्थानि च मे परोगुंसि च मे शरीराणि च मे ज्येष्ठ्यञ्च मे आधिपत्यञ्च मे मन्युश्च मे भामश्च मे मश्च मे अम्भश्च मे जेमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वर्ष्मा च मे द्राहुया च मे वृद्धञ्च मे वृद्धिश्च मे सत्यञ्च मे श्रद्धा च मे जगच्च मे धनञ्च मे वसिश्च मे त्विषिश्च मे क्रीडा च मे मोदश्च मे जातञ्च मे जरिष्यमाणञ्च मे सूक्तञ्च मे सुकृतञ्च मे वित्तञ्च मे वेद्यञ्च मे भूतञ्च मे भविष्यच्च मे सुगञ्च मे सुपथञ्च मे रद्धञ्च मरुद्धश्च मे क्लप्तञ्च मे क्लुप्तश्च मे मतिश्च मे सुमतिश्च मे शञ्च मे मयश्च मे प्रियञ्च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणञ्च मे अन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महच्च मे संविच्च मे ज्ञात्रञ्च मे सूश्च मे प्रसूश्च मे शीरञ्च मे लयश्च मे रतञ्च मे मृतञ्च मे यक्ष्मञ्च मे रामयश्च मे जीवादुश्च मे दीर्घायुत्वञ्च मे निमित्रञ्च मे भयञ्च मे सुखञ्च मे शीरञ्च मे सूषा च मे सुधरञ्च मे ऊर्च मे सूनृता च मे पयश्च मे रथश्च मे घृतञ्च मे मधुच मे शक्तिश्च मे चुपीतिश्च मे कृषिश्च मे वृष्टिश्च मे जयत्रञ्च औद्भिद्यञ्च मे रेश्च मे रायश्च मे पुष्टंच मे पुष्टिश्च मे विभुच मे प्रभुच मे बहुच मे भूयश्च मे पूर्णंच मे पूर्णतरंच मे कृतश्च मे कूयवाश्च मे अन्नंच मे क्षुश्च मे व्रेहेश्च मे देवाश्च मे माशाश्च मे जराश्च मे मुद्गाश्च मे खल्वाश्च मे गोधूमाश्च मे मुसराश्च मे प्रियंगवश्च मे नवश्च मे श्यामाकाश्च मे निवाराश्च मे अश्माच मे मृत्तिकाच मे गरेश्च मे पर्वताश्च मे सिकताश्च मे वनस्पतयश्च मे हिरण्यञ्च मे यश्च मे शेषंच मे त्रपुश्च मे श्यामंच मे लोहंच मे अग्निश्च मे आपश्च मे वीरधश्च मोटधश्च मे किट्टपच्यंच मे ग्राम्याश्च मे पशुवारण्याश्च यज्ञेन कल्पन्तां वित्तंच मे वित्तश्च मे भूतिश्च मे वसुच मे वसतिश्च मे कर्मच मे शक्तिश्च मे अर्धश्च मे एवश्च मे इतिश्च मे गतिश्च मे अग्निश्च मे इन्द्रश्च मे सोमश्च मे इन्द्रश्च मे सविताश्च मे इन्द्रश्च मे सरस्वती च मे इन्द्रश्च मे पूषाच मे इन्द्रश्च मे बृहस्पतिश्च मे इन्द्रश्च मे मित्रश्च मे इन्द्रश्च मे वरुणश्च मे इन्द्रश्च मे त्वष्टा च मे इन्द्रश्च मे धाता च मे इन्द्रश्च मे विष्णुश्च मे इन्द्रश्च मे श्विनो च मे इन्द्रश्च मे मरुतश्च मे इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवी च मे इन्द्रश्च मे अन्तरिक्षं च मे इन्द्रश्च मे द्यौश्च मे इन्द्रश्च मे दिशश्च मे इन्द्रश्च मे मूर्धा च मे इन्द्रश्च मे प्रजापतिश्च मे इन्द्रश्च मे आगोषश्च मे रश्मिश्च मे दाभ्यश्च मे अधिपतिश्च मे उपागोषश्च मे अन्तर्यामश्च मे इन्द्रवायुश्च मे मैत्रावरुणश्च मे अश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मध्ये मे आग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मे अर्धग्रहाश्च मे दिग्राह्याश्च मे इन्द्राग्नश्च मे वैश्वदेवश्च मे मृत्वितीयाश्च मे माहेन्द्रश्च मे आदित्यश्च मे सावित्रश्च मे सारस्वतश्च मे पौष्णश्च मे पात्नीवतश्च मे हारयोजनश्च मे युध्मश्च मे बर्हिश्च मे वेदिश्च मे धृष्णियाश्च मे धृश्च मे जमदाश्च मे ग्रावाणश्च मे श्वरश्च मे उपरवाश्च मे धिषमणे च मे द्रोणकलहश्च मे वायुव्यानि च मे पोतभक्ष माधवीयश्च मे आग्नेध्वंच मे हविर्धानञ्च मे गृहाश्च मे सदश्च मे पुरोडाशाश्च मे पतिताश्च मे बभ्रतश्च मे सुगाकारश्च मे अग्निश्च मे घर्मश्च मे अर्कश्च मे सूर्यश्च मे प्राणश्च मे अश्वमेधश्च मे पृथिवी च मे दिदिश्च मे द्यौश्च मे शक्वरे रंगुल योधश्च मे ज्ञान कल्पन्ता मृत्यु मे सामच मे स्तोमच मे दिच्च मे दीक्षा मे दपच्च मे अर्धश्च मे वृतञ्च मे होरात्रियोर्वृष्ट्या बृहद्रहसंतरेण मे ज्ञान कल्पेतां गर्भाश्च मे वत्साश्च मे त्रियवश्च मे त्रिवे च मे दित्यवाच्च मे दित्युहि च मे पञ्चावश्च मे पञ्चावी च मे त्रिवत्सश्च मे त्रिवत्सा च मे दुर्जवाच्च मे दुर्जोहि च मे पष्टवाच्च मे पष्टोहि च मोक्षा च मे वशा च मे ऋषभच्च मे वेच्च मे नड्भाञ्च मे धेनुश्च मे आयुर्यज्ञेन कल्पतां प्राणो यज्ञेन कल्पतां अपानो यज्ञेन कल्पतां व्यानो यज्ञेन कल्पतां चक्षुर्यज्ञेन कल्पतां गुश्रोत्रं यज्ञेन कल्पतां मनो यज्ञेन कल्पतां वाग् यज्ञेन कल्पतां आत्मा यज्ञेन कल्पतां यज्ञो यज्ञेन कल्पताम् एका च मे त्रिस्रश्च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशतिश्च मे त्रयस्त्रिंशतिश्च मे चतुस्रश्च मे अष्टोच मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशतिश्च मे षट्त्रिंशतिश्च मे चत्वारिंशतिश्च मे चतुश्चत्वारिंशतिश्च मे अष्टाचत्वारिंशतिश्च मे
वाजश्च प्रसवश्चापिजश्च क्रतुश्च सुवश्च मूर्धा च विष्णुश्चाञ्जायनश्चान्त्यश्च भुवनश्चाधिपतिश्च इडाद्यवहुर्मरुर्यज्ञनिर्बृहस्पतिरुक्थामदानि सगुंषि सद्विश्वे देवाः सूक्तवाचः पृथिवीमातर्मामाहिगुंषेर्मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतीं देवेभ्यो वाचमुद्यासगुं शुश्रूषेण्यां मनुष्येभ्यस्तन्मा देवा अवन्तु शोभायै पितरोनुमदन्तु ओम शांति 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 सहस्रशीरुषा पुरुषः सहस्राक्षः सहस्रपात् सभूमिं विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतं यच्च भव्यम् उतामृतत्वस्येषानः यदन्नेनातिरोहति एतावानस्य महिमा अतोऽध्यायागश्च पुरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्वपदेत् पुरुषः पादोऽस्येह भवात् पुनः तातो विश्वन्यक्रामदु शासनानशने अभि तस्माद् विराड जायिता विराजो अधिपुरुषः स जातो अत्यरिच्यता पश्चाद्भविमथो पुरः यत्पुरुषेण हविषा देवायज्ञमतं वदा वसन्तो अस्यासीदाज्यं ग्रीष्मयुग्मः शरत्थविः सप्तास्यासन् परिधयः त्रिस्सप्तसमिधः कृताः देवायज्ञं तन्वानाः अपद्धन् पुरुषं पशुं तम यज्ञं बर्हिः प्रोक्षन्नु पुरुषं जातमग्रतः तेन देवा यजन्ता साध्यारणयश्च ये तस्माद्यज्ञात् सर्वभूतः सम्भृतं वृषदाज्यं पशुगुस्तागश्चक्रे वायव्यानु आरण्यान् ग्राम्याश्च ये तस्माद्यज्ञात् सर्वभूतः अद्य सामान्यजज्ञरे छन्दागुंसजज्ञरे तस्मात् यजुस्तस्मादजायत तस्मादश्वा अजायन्त ये केचो भयादतः गावो हजिज्ञिरे तस्माज्जाता अजावयः यत्पुरुषं व्यदधुः कतिधा व्यकल्पयन् मुखं किमस्य गौबाहु गावूरूपादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरू तदस्य यद्वैश्यः पद्भ्यागं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षं शीर्ष्णोद्यौ समवर्तत पद्भ्यां भूवृद्धिश्रोत्रात् तथा लोकागुम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमस्तु वारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदनु यदास्ते धाता पुरस्ताद्यमुदारिहर शक्रः प्रविद्वान् प्रतिशश्चरस्रः तमेवं विद्वान् मृते भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् तेहनाकं महिमा सृजन्ते यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः सम्भूतः पृथिव्यैरसाच्च विश्वकर्मणः समवर्तताधि तस्य त्वष्टा विदधद्रोपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वान् मृते भवति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः प्रजानन्ति योनिं मरीचीनां पदमिच्छन्ति वेधसः यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो ऋचाय ब्राह्मये रजं ब्राह्मण जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा संवसे ह्रीश्च ते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्यात्तम् इष्टं मनिषाण अमुं मनिषाण सर्वं मनिषाण तच्छञ्जोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये देवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जि गातु भेडजं शन्नो अस्तु द्विपदे शञ्चतुष्पदे ओम शांति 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 जातवेदसे सुनवाम सोममराति यतो निदहाति वेदः सनः परुषदति दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यग्निः तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टां दुर्गां देवीं शरणमहं प्रपद्ये सुतरसितरसे नमः अग्ने त्वं पारया नव्यो अस्मान् सुवस्तिभिरति दुर्गाणि विश्वा पूश्च पृथ्वी बहुलान उर्वी भवातोकायतन यायशंयो विश्वानिनो दुर्गः जातवेदस्सिन्धुन्न नावादुरितादिवर्षि अग्ने अत्रिवन्मनसा गृणानोऽस्माकं बोध्यविता तनूनां पृतनाचितगुंसः मानमुग्रमग्नियुः वेव परमात् सधस्तात् सनः परुषदति दुर्गाणि विश्वाक्षामद्देवो अतिदुरितात्यग्निः प्रत्नोषिकमीढ्यो ध्वरेण सनाच्च होतान्नव्यश्च सत्सि स्वाञ्चाग्ने तनुवं विप्रयस्वास्मभ्यन्तुभगमायुजस्व गोभिर्जुष्टमैजोनिषक्तं तवेन्द्र विष्णोरुणसञ्चरेम नाकस्य पृष्ठमभिदं वधानो वैष्णवीं लोकैहमादयन्तां कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गिः प्रचोदयात्
ఓం శాంతి శాంతి శాంతి. సద్యో జాతం ప్రపద్యామి సద్యో జాతాయ వై నమో నమః. భవే భవేనాతి భవే భవస్వమాం భవోద్భవాయ నమః. వామదేవాయ నమో జ్యేష్ఠాయ నమ శ్రేష్ఠాయ నమో రుద్రాయ నమ కాలాయ నమ కల వికరణాయ నమో బల వికరణాయ నమో బలాయ నమో బల ప్రవదనాయ నమ సర్వభూతదమనాయ నమో మనోన్మనాయ నమ. అఘోరేభ్యోత్థఘోరేభ్యో ఘోరఘోరతరేభ్యः సర్వేభ్యः సర్వశర్వేభ్యో నమస్తే అస్తు రుద్రరూపేభ్యः. తత్పురుషాయ విద్మహే మహాదేవాయ ధీమహి తన్నో రుద్ర ప్రచోదయాత్. ఈశాన సర్వ విద్యానాం ఈశ్వర సర్వభూతానాం బ్రహ్మాధిపతిర్బ్రహ్మణోధిపతి బ్రహ్మా శివో మే అస్తు సదా శివో. నమో హిరణ్యబాహవే హిరణ్యవర్ణాయ హిరణ్యరూపాయ హిరణ్యపతయేంబికాపతయ ఉమాపతయే పశుపతయే నమో నమః. రతగం సత్యం పరం బ్రహ్మ పురుషం కృష్ణపింగళం ఓర్ధ్వరేదం విరూపాక్షం విశ్వరూపాయ వై నమః. సర్వో వై రుద్రస్తస్మై రుద్రాయ నమో అస్తు. కద్రుద్రాయ ప్రచేతసే మే ధృష్టమాయ తవ్యసే ఓచే మశంతవగం హృదే సర్వో ఏష రుద్రస్తస్మై రుద్రాయ నమో అస్తు. ఓం శాంతి శాంతి శాంతి.